अथ दशमोऽध्यायः। विदुर उवाच अन्तर्हिते भगवते ब्रह्मालोकपितामहः प्रजाः ससर्ज कतिदा दैहिकीर्मानसेर्विभुः ये च मे भगवन् पृष्टास्त्वय्यर्था बहुवित्तम तान् वदस्वानुपूर्व्येण छिन्दिनः सर्वसंशयान्। सूत उवाच एवं सञ्चोदितस्तेन शत्राकौशारवो मुनिः प्रीतप्रत्याहतान् प्रश्नान् हृदि स्थानथ भार्गव। मैत्रेय उवाच विरिञ्चोऽपि तथा चक्रे दिव्यं वर्षशतं तपः आत्मन्यात्मानमावेश्य यदाह भगवानजः तद्विलोक्याब्जसम्भूतो वायुना यदधिष्ठितः पद्ममम्बश्च तत्कालकृतवीर्येण कम्पितम् तपसा ह्येदमानेन विद्यया चात्मसंस्थया विवृद्धविज्ञानबलो न्यपाद्वायुं सहाम्बसा तद्विलोक्य वियद्व्यापि पुष्करं यदधिष्ठितम् अनेन लोकान् प्राग्लीलान् कल्पितास्मित्यचिन्तयत् पद्मकोशं तदाविश्य भगवत्कर्मचोदितः एकं व्यवांक्षे दुर्धा त्रिधा भाव्यं द्विसप्तधा एतावान् जीवलोकस्य संस्थाभेदः समाहृतः धर्मस्य ह्यनिमित्तस्य विपाकः परमेष्ट्यसौ। विदुर उवाच यदात्तबहुरूपस्य हरेरद्भुतकर्मणः कालाख्यं लक्षणं ब्रह्मन् यथा वर्णयनः प्रभो। मैत्रेय उवाच गुणव्यतिकराकारो निर्विशेषो प्रतिष्ठितः पुरुषस्तदुपादानमात्मानं लीलया सृजत् विश्वं वै ब्रह्म तन्मात्रं संस्थितं विष्णुमायया ईश्वरेण परिच्छिन्नं कालेनाव्यक्तमूर्तिना यथेदानीं तथाग्रे च पश्चादप्येतदीदृशम् सर्गो नवविधस्तस्य प्राकृतो वैकृतस्तु यः कालद्रव्यगुणैरस्य त्रिविधप्रतिसङ्क्रमः आद्यस्तु महतः सर्गो गुणवैषम्यमात्मनः द्वितीयस्त्वहमो यत्र द्रव्यज्ञानक्रियोदयः भूतसर्गस्तृतीयस्तु तन्मात्रो द्रव्यशक्तिमान् चतुर्थ ऐन्द्रियसर्गो यस्तु ज्ञानक्रियात्मकः वैकारिको देवसर्गः पंचमो यन्मयं मनः षष्ठस्तु तमसस्सर्गो यस्तु बुद्धे कृतप्रभो षडिमे प्राकृताः सर्गा वैकृतानपि मे शृणु रजो भावो भगवतो लीलेयं हरिमेधसः सप्तमो मुख्यसर्गस्तु षड्विधस्तस्तु शांचयः वनस्पत्योषधिलतास्त्वक्साराविरुधोद्रुमः उक्स्रोतसस्तमः प्राया अन्तःस्पर्शा विशेषिणः तीरश्चामष्टमः सर्गः षोष्टाविंशद्विदो मतः
अविदो भूरितमसो ग्राणज्ञा हृद्यवेदिनः गौरजो महिषकृष्णः सूकरो गवयोरुरुः द्विषफा पशवश्चेमे अविरुष्टश्च सत्तम हरोश्वरोश्वतरो गौरः शरभश्च मरी तथा एते चैकशपाक्षत्तः शृणु पञ्चनखान् पशून् श्वाश्रुगालो वृको व्याघ्रो मार्जारशशल्लकौ सिंह कपिर्गजः कूर्मो गोधा च मकरादयः कङ्कगृद्रवटश्येन भासभल्लूकबर्हिणः हंस सारसचक्राह्वकाकोलोकादयः खगः अर्वाक्स्रोतस्तु नमः क्षत्तरेकविदो नृणाम् रजोदिकाः कर्मपरा दुःखे च सुखमानिनः वैकृतास्त्रय एवैते देवसर्गश्च सत्तम वैकारिकस्तु यः प्रोक्तः कौमारस्तु भयात्मकः देवसर्गश्चाष्टविधो विबोधः पितरोऽसुरः गन्धर्वाप्सरसस्सिद्धा यक्षरक्षांसि चारणः भूतप्रेतपिशाचाश्च विद्याद्रा किन्नरादयः दशैते विदुराख्यातः सर्गास्ते विश्वसृक्कृतः अतः परं प्रवक्ष्यामि वंशान्मन्वन्तराणि च एवं रजप्लुतस्रष्टा कल्पादिष्वात्मभूर्हरिः रुजत्यमोघसङ्कल्प आत्मैवात्मानमात्मना इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे दशमोऽध्यायः।